न्यायेन मार्गेण गीताः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु काले वर्षतु पर्जन्यः पृथिवी सस्यशालिनी देशो यन्त्रोपरहितः ब्राह्मणाः सन्तु निर्भयाः ॐ निधनपतये नमः निधनपदान्विताय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः सुवर्णाय नमः सुवर्णलिङ्गाय नमः सर्वाय नमः सर्वलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः ज्वलाय नमः ज्वललिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः आत्माय नमः आत्मलिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः एतत् सोमस्य सूर्यस्य